येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। श्रोत्रार्हन्ते चणैर्पुण्यैर्महर्षिविरहर्दिवं तोष्टूयमानोऽप्यगुणो विभर्विजयते तराम्। कृदन्तप्रकरणे सम्प्रति वयं अन्तः इति सूत्रे भवामः। अन्तः इति एकपदं सूत्रम्। अनेन सूत्रेण नत्वं विधीयते। रसाभ्यां नोणः समानपदे इति अधिकारे इदं सूत्रं वर्तते। तत्र रसाभ्यां नोणः समानपदे इति सूत्रात् पद इति अनुवर्तते। रसाभ्याम् इति तत् अधिकारे वर्तते। पदस्य अन्तः पदान्तः, तस्य पदान्तस्य अनितेः इति पूर्वमेकं सूत्रमस्ति। तत् सूत्रम् अत्र अनुवर्तते। पदान्तस्य अनितेः रसाभ्यां नोणसमानपदे इति सूत्रात् नः इति षष्ठ्यन्तं पदमनुवर्तते। पदान्तस्य अनितेः नस्य नत्वं स्यात् उपसर्गादसमासेऽपि नोपदेशस्य इति सूत्रात् उपसर्गात् इति अनुवर्तते। उपसर्गात् इत्यस्य उपसर्गस्थात् इत्यर्थः। एवञ्च उपसर्गस्थात् पदान्तस्य अनितेः नस्य नत्वं स्यात् उपसर्गस्थानिमित्तात् परश्चेत् इति। हे प्राण इति उदाहरणम्। अत्र अनप्राणने प्र इति उपसर्गपूर्वक अनप्राणने इति धातुः स्वीक्रियते। तस्मात् क्विप् च इति सूत्रेण क्विप् प्रत्ययः। प्र अन् क्विप्। क्विप् सर्वलोपे गच्छति। प्र अन् इति जातम्। इदानीम् अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः हे प्राण इति प्रान् इति जातम्। तस्य संबोधना विभक्तौ एकवचने प्रान् सु हलिङ्यादिना सुलोपः। इदानीं नलोपः प्रातिपदिकान्तस्य इति नलोपे प्राप्ते नङि सम्बुद्ध्योः इत्यनेन नलोपः निषिध्यते। तदानीम् अन्तः इति सूत्रम् अत्र प्रवर्तते। पदान्तस्य अनितेः अनप्राणन इति धातुः वर्तते। अनप्राणन इति धातोः पदान्तस्य नस्य नकारः अत्र अस्ति प्रान् इति, तस्य णत्वं भवति उपसर्गस्थानिमित्तात्। सर्वत्र णत्वकरणे रेफः अथवा शकारः अपेक्षितः। अतः तदस्ति उपसर्गे निमित्तमस्ति। प्र इत्यत्र रेफः वर्तते। अतः णत्वे हे प्राण इति। अग्रे मित्रशीः इति रूपं साधनीयम्। मित्राणि शास्ति इति लौकिकविग्रहवाक्ये मित्र इति उपपदे शास अनुशिष्टौ इति धातोः क्विप् च इति सूत्रेण क्विप् प्रत्ययः विधीयते। कर्तरि क्विप् प्रत्ययः। उपपदमतिङ् इत्यनेन उपपदसमासः, सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुक्। मित्र शास् क्विप्। क्विप् अयं सर्वलोपी गच्छति। मित्र शास् इति वर्तते। इदानीं शास इदं हलोः इति एकं सूत्रमस्ति। शास उपदायाः इत् स्यात् अङि हलादौ ङिति इति तस्य सूत्रस्य अर्थः। प्रकृते शा इति आकारस्य इत्वे मित्र शिस् इति जातं। मित्र शिस्। इदानीं कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ मित्रशिस् सु हलिङ्यादिना सुलोपे। इदानीं मित्रशिस् इति जाते ससजुषो रुः पदान्तस्य सस्य सजुशब्दस्य च रुः स्यात् इति ऋत्वे अर्वोरुपदाया दीर्घ इकः रेपवान्तस्य धातुरुपदायाः इको दीर्घ स्यात् इति दीर्घे मित्रशीर् विसर्गे मित्रशीः इति रूपं सिद्ध्यति। आशासः कौ उपदायाः इत्त्वं वाच्यम् इति एकं वार्तिकम् अत्र अस्ति। इदानीम् आङ् इति उपसर्गपूर्वक शास अनुशिष्टौ इति धातुः। आङ्शासु इच्छायाम् इति एकं वार्तिकं वर्तते। आङ्शासु इच्छायाम् इति वार्तिकेन आङ् इति उपसर्गपूर्वक इच्छायां विद्यमान शास् धातोः
आत्मनेपदी अनेन वार्तिकेन विधीयते। आत्मनेपदे आ शास् इति जातम्। इदानीम् आशासः क्विप् च इति सूत्रेण क्विप् प्रत्ययः आ शास् इति जातम्। इदानीम् अत्र शास इदं हलोः इत्यनेन इत्वं न प्रवर्तते। कुतः इति चेत् शास इदं हलोः इति सूत्रे परस्मैपदे इति अनुवर्तते। परस्मैपदे विद्यमानस्य शास् धातोः अङि हलादौ उपदायः इत्वं विधीयते। प्रकृते तु आङ्शासु इच्छायामिति आङ्पूर्वकः शास धातुः आत्मनेपदे वर्तते। अतः इत्वे अप्राप्ते इत्वविधानाय इदं वार्तिकम् आरभ्यते। आशासः कौ उपधायः इत्वं वाच्यम् इति। कौ उपदायः इत्वम् अनेन सूत्रेण भवति। आ शिस् इति जातम्। इदानीं पूर्ववत् प्रक्रिया। आ शिस् आशिर् शीर् आशीः इति। अग्रे गृ निगरणे इति धातुः वर्तते। तस्मात् क्विप् च इति सूत्रेण क्विप् प्रत्ययः विधीयते। क्विप् प्रत्यये गृ क्विप् क्विप् सर्वलोपि रुत इद्धातोः इति एकं सूत्रमस्ति। रुदन्तस्य धातोः इत्वं स्यात् प्रत्यये परे। इत्वे रपरत्वे गिर् इति जातं। गिर् सु। इदानीं र्वोरुपदाया दीर्घ इकः इत्यनेन उपदायाः दीर्घे गीर्, सुलोपे विसर्गे गीः। एवमेव पृपालनपूर्णयोः इति धातोः क्विपि उदोष्ठ्यपूर्वस्य इत्यनेन उत्वे रपरत्वे र्वोरुपदायाः इत्यनेन दीर्घे पूः इति रूपं सिद्ध्यति। तनुं छादयति इति विग्रहे, तनुं छादयति इति विग्रहे तनु इति उपपदे छादि इति छदिर्धातोः णिचि छादि इति भवति। तस्मात् क्विप् च इत्यनेन क्विप् प्रत्ययः विधीयते। इदानीं तनु ङस् छादि क्विप् क्विप् सर्वलोपि उपपदसमासः सुपो धातु इति सुपः लुक्। तनु छादि क्विप् नेरण्णिटि अनिडादौ आर्धधातुके परे नेर्लोपः स्यात् इत्यनेन निलोपः भवति। तत्र इदानीम् एकं छादेः इदानीं ह्रस्वविधायकम् एकं सूत्रं तनु छाद् इति वर्तते। छात् इति आकारस्य ह्रस्वः वक्तव्यः। तदर्थं सूत्रमाह इस् मन्त्रन् क्विषु च इति। इस् मन्त्रन् क्विषु च इति पदच्छेदः द्विपदम् इदं सूत्रम्। इश्च मंश्च त्रंश्च क्विप् च इस् मन्त्रन् क्वयः तेषु इस् मन्त्रन् क्विषु क्विषु इति। छादेर्घे द्युपसर्गस्य इति सूत्रात् छादेः इति अनुवर्तते। खचि ह्रस्वः इत्यतः ह्रस्वः इति अनुवर्तते। एवञ्च येषु छादेः ह्रस्वः स्यात् येषु परेषु इस् मन्त्रन् क्वे इति एतेषु प्रत्ययेषु परेषु छादेः ह्रस्वः स्यात्। प्रकृते तनु छाद् इति आसीत्। क्विप् प्रत्यये परे छात् इत्यस्य ह्रस्वः छद् इति भवति। तनुच्छत् इति। तनुच्छत्। इस् शब्दस्य इस् प्रत्ययस्य उदाहरणं छदिः इति। मन् प्रत्ययस्य उदाहरणं छद्म इति। त्रन् प्रत्ययस्य उदाहरणं छत्रम् इति। कौतु तनुच्छत् इति उदाहरणम्। इदानीं प्रतान् इति रूपं साधनीयं। प्र इति उपसर्गपूर्वक तम धातुः प्र इति उपसर्गपूर्वक तनु विस्तारे तम प्रताम तन् इति तम इति धातुः। प्रतम क्विप् क्विप् सर्वलोपि प्रतम इति स्थिते अनुनासिकस्य क्विझलोः क्ङिति इति एकं सूत्रमस्ति। अनुनासिकस्य उपदायाः दीर्घः स्यात् कौ झलादौ च क्ङिति। क्विप् प्रत्ययः अस्ति। अतः
अनुनासिकस्य उपधायाः लोपे प्रताम् इति जातम्। इदानीं मोनो धातोः मान्तस्य धातोः नः स्यात् सौ इति मकारस्य नकारः प्रतान् इति रूपं सिद्ध्यति। अग्रे एवं न तनुविस्तारे इत्येव धातुः, मया किञ्चित् अन्यथा उक्तं। तनुविस्तारे इति धातुः प्र इति उपसर्गपूर्वक क्विप् प्रत्ययः प्रतन् क्विप्। इदानीम् अनुनासिकस्य कुज्झलो इत्यनेन दीर्घः प्रतान् इति सु। अग्रे शम उपशमे शम उपरमे इति धातुः, तस्मात् धातोः क्विप् च इति सूत्रेण कर्तरि क्विप् प्रत्ययः। इदानीं प्रशम् इति अस्ति, अनुनासिकस्य क्विझलोः क्ङिति इति सूत्रेण क्वि प्रत्ययः विधीयते, उपधायाः दीर्घः विधीयते। ततः मोनो धातोः मान्तस्य धातोः नः स्यात् सौ इति नकारे प्रशान् प्रशान् प्रशामो प्रशामः इति भवति। अग्रे अक्षद्युः इति रूपं साधनीयम्। अक्षैः दीव्यति इति विग्रहे अक्ष इति उपपदे दिवक्रीडा विजिगीषा व्यवहार द्युतिस्तुति मोद मद स्वप्न कान्तिगतिषु इति अर्थे विद्यमान दिवधातोः क्विप् च इति सूत्रेण क्विप् प्रत्ययः विधीयते। अक्ष भिस् दिव क्विप् उपपदमतिं सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुग् विधीयते। किं जातम्? अक्ष दिव क्विप् सर्वलोपि। इदानीं छुवोषूड अनुनासिके च इति एकं सूत्रमस्ति। सतुक्कस्य छस्य वस्य च क्रमात् ष ऊठ् एतावादेशौ स्तः क्वौ झलादौ च क्ङिति प्रकृते क्विप् प्रत्ययः वर्तते, वान्तः वर्तते, अतः ऊठ् इति आगमः भवति। अक्ष दि ऊ वकारस्य स्थाने इको एणचित्यनेन एणादेशे अक्षद्यू सुबन्तत्वात् प्रातिपदिकसंज्ञायां कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ अक्षद्यूः इति। एवमेव जूः ज्वर इति धातोः क्विप् च इति सूत्रेण क्विपि ज्वर् क्विप् क्विप् सर्वलोपि ज्वर त्वर श्रव्य विमवा उपधायाश्च इति एकं सूत्रमस्ति। तेन ज्वर इत्यत्र ज्वर त्वर श्रव्य विमवा उपधायाश्च इत्यनेन ऊठ आगमः रेपस्य स्थाने एवं उपदा ज्वर् इत्यत्र वकारस्य स्थाने ज्वरः ज्वरधातोः क्विपि अकार वकारयोः एकस्मिन् इदानीम् ऊठ आगमः विधीयते। ज्व व इत्यस्य ज ऊर् जूर् विसर्गे जूः जूः जूरौ जूरः इति। एवमेव त्वर त्वरणे इति धातुः क्विप् च इति सूत्रेण क्विप् प्रत्ययः विधीयते। त्वर इत्यत्र त्वर् इत्यत्रापि तथैव त्वर् त्वर् वकार अकारयोः ऊठ् त ऊर् तूर् तूः तूः तुरौ तुरः इति। तूः तूरौ तूरः। ज्वर त्वर स्रव स्रव इति धातुः स्रव धातोः क्विप् प्रत्ययः। अत्रापि स्रव इत्यत्र व इत्यस्य उ सृ उ स्रूः। तदनन्तरं ज्वर त्वर स्रव अव धातुः अव धातोरपि ऊठ् ऊठि अव इत्यस्यैव उ इति आगमः उ इत्येव भवति। प्रत्ययः आगमः एव अत्र श्रूयते ऊः। जनान् जनान् अवति अवधातुः जनान् अवति इति जनौः जन इति उपपदे अवबन्धने इति धातोः क्विप् प्रत्ययः। ज्वर त्वर श्रव्य विमवा उपधायाश्च इति सूत्रेण औ इति धातोः सम्पूर्णस्य स्थाने उ जन ऊ इति जातम्। इदानीम् अत्र एत्येधत्यूट्सु आद्गुणः इत्यनेन गुणः प्राप्तः तद्बाधित्वा एत्येधत्यूट्सु इत्यनेन ऊढ आगमः विधीयते जनौः इति भवति। जनौः जनावौ जनावः इति। किमर्थम् एतदुक्तम् इत्युक्ते एत्येधत्यूट्सु इति सूत्रे शब्दरत्ने
एतद्विषये कश्चन अंशः वर्तते, अतः एतत् किञ्चित् ध्यानेन अस्माभिः अवगन्तव्यमस्ति। अग्रे मूहु मुवौ मुवः इति। मूहु इत्यत्र ममु इति धातुः क्विप् प्रत्ययः। अत्रापि अकारवकारयोः ऊठ् ज्वारा त्वरा त्रिव्यवे मवा मव इति धातुः। मु ऊ मूहु मूहु मु औ इति स्थिते मुवौ अनेकाचत्वात् गति नाम सुम्वौः इति अस्ति इति मन्ये। सु इति उपसर्गपूर्वक मूहु मुवौ मुवः केवल मव धातोः किम् किमपि उपपदे नास्ति, कोऽपि शब्दः उपपदे नास्ति, केवल मव धातुः तस्य ऊठ् इति आगमः। मूहु मुवौ मुवः मू औ इदानीम् उवङादेशः। मूहु मुवौ मुवः अचिष्णु धातु भ्रुवां योर्यङ्वङौ स्नु प्रत्ययान्तस्य धातोः विवर्णोवर्णान्तस्य च योङ्वङस्तः असवर्णे अचि मुवौ मुवः इति। सु इति उपसर्गपूर्वक मव धातोः ऊठि सुमूः इति अस्ति। सुमू औ इति स्थिते इदानीम् अनेकाचत्वात् गतिपूर्वत्वाच्च एरनेकाचो संयोगपूर्वस्य असंयोगपूर्वो न भवति यः न ओसुपि असंयोगपूर्वो न भवति यः वर्णः तदन्तो यो धातुः तदन्तस्य अनेकाचः अङ्गस्य यण् स्यात् अजादौ सुपि इति यणादेशे मुवौ मुवः इति भवति। अग्रे मूर्च्छा इति धातुः। मूर्च्छा धातोः क्विप् प्रत्ययः क्विप् सर्वलोपी। इदानीं राल्लोपः इति छकारस्य लोपे मुर् इति जातं। ततः मुर् सुलोपे र्वोरुपदाया दीर्घ इकः इति सूत्रेण उपदादीर्घे मूहु इति रूपं। मूहु मुरौ मुरः इति अत्र। एवमेव धुर्वी इति धातुः। धुर्वी धातोः क्विप् प्रत्यये राल्लोपः इति वकारस्य लोपः। धुर् र्वोरुपदायाः इति उपदायाः दीर्घः। धूः धुवौ धुवः धूः धुरौ धुरः धुरं धुरौ धुरः धुरा धूर्भ्याम् इति एवं रूपाणि भवन्ति। अग्रे अस्माभिः अङ्गगत् इति रूपं साधनीयमस्ति। तदर्थम् अङ्गं गच्छति। अङ्ग इत्युक्ते अङ्गदेशं गच्छति इत्यर्थः। कलिङ्गं गच्छति, अङ्गं गच्छति, आन्ध्रं गच्छति, आन्ध्रगत्, कलिङ्गगत्, अङ्गगत् इति उदाहरणानि भवन्ति। तदर्थं सूत्रमाः तदर्थं प्रक्रियामाः अङ्गं गच्छति इति विग्रहे अङ्ग इति उपपदे गमधातोः क्विप् च इति सूत्रेण क्विप् प्रत्ययः। अङ्ग ङस् गम क्विप् उपपदमतिं सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुक्। इदानीम् अङ्ग गम् इति वर्तते। गमः क्वौ इति एकं सूत्रं। गमः इति द्विपदं सूत्रं। गमः क्वौ इति। गमः इति षष्ठी विभक्ति एकवचनं। गमः इति षष्ठी विभक्ति एकवचनं। क्वौ इति क्वि इत्यस्य सप्तमी विभक्ति एकवचनम्। अनुदात्तोपदेशवनितितनो इत्यादीनाम् अनुनासिकलोपो झलिक् इत्यतः अनुनासिकस्य इति अनुवर्तते। एवञ्च अनुदात्तोपदेशवनितितनो इत्यादीनाम् अनुनासिकलोपः इत्यपि अनुवर्तते। एवञ्च अनुनासिकलोपः स्यात्। गमः इति अवयवषष्ठी। गमधातोः अवयवः यः अनुनासिकः तस्य लोपः स्यात् क्वौ क्वि प्रत्यये परे इति। अङ्ग गम् इति आसीत्। क्वि प्रत्यये प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन आनीय क्वि प्रत्यये परे गम् इति मकारस्य अनुनासिकस्य लोपे अङ्ग ग इति जातम्। इदानीं ह्रस्वान्तः धातुः अस्ति इति कृत्वा ह्रस्वस्य पितिकृति तुक् इत्यनेन धातोः तुगागमः भवति। तुक् कित्वात् अन्तावयवः भवति। आद्यन्तौ टकितौ अङ्गगत् इति रूपं
सिद्ध्यति अंगगत गमादीनामिति वक्तव्यम् केवल गमः क्वौ इति सूत्रे गमधातोः अनुनासिकस्य लोपः इति न गमधातुना सह इतोपि बहवः धातवः सन्ति तेषामपि अनुनासिकस्य लोपः भवति इति वक्तव्यम् इति अस्य वार्तिकस्य अर्थः। तथा हि एकैकं पश्यामः। परीतत् इति परीतत् पुरीतत् इति पुरिः नाम पुरीतत् इति पुरिः हृदयाख्यः मांसखण्डविशेषः तं तनोति नाम आच्छादयति इति विग्रहः। हृदयकमलाच्छादकः मेदोविशेषः इति। इदानीं पुरिं तनोति पुरिं तनोति इति विग्रहे तनुविस्तारे धातोः क्विप् प्रत्ययः पुरि तन क्विप् क्विप् सर्वलोपी पुरि तत् इति तन् इति स्थिते इदानीं गमः क्वौ गमादीनामिति वक्तव्यम् इति वार्तिकेन तन् इति नकारस्य लोपः पुरि ता इति जातम्। इदानीं ह्रस्वस्य पितृकृति तुक् इत्यनेन तुगागमे पुरि तत् इति रूपं सिद्ध्यति। अत्र पुरि इति न हि वृति वृषि तनिषु क्वौ इति सूत्रेण पुरि इत्यस्य दीर्घः न हि वृति वृषि इत्यादि सूत्रेण दीर्घः पुरि तत्। एवं संयत समिति उपसर्गपूर्वक यम धातोः क्विप् प्रत्ययः सं यम सं यम क्विप् क्विप् सर्वलोपी सं यम गमादीनामिति वक्तव्यम् इत्यनेन अनुनासिकलोपः ह्रस्वस्य पितृकृति तुक् इत्यनेन तुगागमः संयत। एवं सुनत नम प्रह्वत्वे शब्दे च सु इति उपसर्गपूर्वक नम इति धातुः नोनः इति नत्वं सम नम क्विप् गमादीनामिति वक्तव्यम् इत्यनेन गम इति मकारस्य अनुनासिकस्य लोपः। किं जातं सु न ह्रस्वस्य पितृकृति तुक् सुनत् सुष्टु नमति इति सुनत्। ऊञ्च गमादीनाम् इति वक्तव्यम् गमादीनाम् ऊञ्च भवति इति लोपश्च नाम गमादीनाम् उपधायाः ऊभावश्च भवति इति वक्तव्यम्। चकारात् अनुनासिकलोपः अत्र समुच्चीयते। उदाहरणं किं भवति इति चेत् अग्रे गूः अग्रे गच्छति इति विग्रहः। अग्रे गच्छति इति विग्रहे अग्र इति उपपदे अग्रे इति उपपदे गमेः अकारस्य ऊभावः गम गकारोत्तरवर्ति अकारस्य गूम मलोपश्च कू अग्रे गूः। अत्र तत्पुरुषे कृतिबहुलम् इत्यनेन अग्रे इत्यस्य अग्रङि इत्यस्य सप्तम्याः अलुक्। एवं अग्रे भ्रूः भ्रमधातुः अग्रे भ्रूः भ्रमधातोः भ्र इति अकारस्य ऊकारः मकारस्य लोपः अग्रे भ्रूः इति। अग्रे गूः अग्रे गच्छति इति अग्रे गूः अग्रे भ्रमति इति अग्रे भ्रूः इति। अग्रे स्थः कच इति सूत्रम् अस्ति। श्वः अग्रिमकक्षायां तत् पठामः। श्रोत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तुष्टूयमानोऽप्यगुणो विभुर्विजेते तराम्।